नमସ୍କାର ଶ୍ରୋତା ବନ୍ଧୁ, ଆମେ ଅଭ୍ୟାସ କରୁଛେ ଶ୍ରୀମଦ୍ ଭଗବତ ଗୀତାର ପଞ୍ଚମ ଅଧ୍ୟାୟ। ଓଂ ଶ୍ରୀ ପରମାତ୍ମନେ ନମଃ। ଅଥ ପଞ୍ଚମ ଅଧ୍ୟାୟଃ। ଅର୍ଜୁନ ଉବାଚ ସନ୍ନ୍ୟାସଂ କର୍ମଣଂ କୃଷ୍ଣ ପୁନର୍ଯୋଗଂ ଚ ସଂସସି ୟଚ୍ଛ୍ରେୟ ଏତୟୋରେକଂ तन्मे ब्रूहि सुनिश्चितं। सन्न्यासं कर्मणं कृष्ण पुनर्योगं च संससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्री भगवान उवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरा बुभौ तयोस्तु कर्म संन्यासात् कर्मयोग विशिष्यते। संन्यासः कर्मयोगश्च निःश्रेयसकरा बुभौ तयोस्तु कर्म संन्यासात् कर्मयोग विशिष्यते। ज्ञेयः सः नित्यसंन्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वही महाबाहो सुखं बन्धात् प्रमुच्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वही महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रबदन्ति न पण्डिताः एकम् अप्यस्थितः सम्यग् उभयोर्बिन्दते फलम्। सांख्ययोगौ पृथक् बालाः प्रबदन्ति न पण्डिताः एकम् अप्यस्थितः सम्यग् उभयोर्बिन्दते फलम्। यत्संख्यौ प्राप्यते स्थानं तद्योग्यैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति। यत्संख्यौ प्राप्यते स्थानं तद्योग्यैरपि गम्यते एकं सांख्य च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्यत् तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपञ्जस्वन्। नैव किञ्चित् करोमीति युक्तो मन्यत् तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वपञ्जस्वन्। प्रलपन् विसृजन् गृह्णन् नुन्मिषन्निमिषन्नपि इन्द्रियाणिन्द्रियार्थेषु वर्तन्त इति धारयन्। प्रलपन् विसृजन् गृह्णन् नुन्मिषन्निमिषन्नपि इन्द्रियाणिन्द्रियार्थेषु
वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिबम्भसाम् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिबम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नासितमात्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति तत्परम् ज्ञानेन तु तदज्ञानं येषां नासितमात्मनः तेषामादित्यवज्ज्ञानं प्रकाशयति तत्परम् तद्बुद्धयः तदात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्यपुनरावृत्तिं ज्ञाननिर्धुतकल्मषाः तद्बुद्धयः तदात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्यपुनरावृत्तिं ज्ञाननिर्धुतकल्मषा विद्याविनयसम्पन्ने ब्राह्मणे गभिहस्तिने सुनीचैव स्वपाके च पण्डितः समदर्शिनः विद्याविनयसम्पन्ने ब्राह्मणे गभिहस्तिने सुनीचैव स्वपाके च पण्डितः समदर्शिनः इहैव तेजैर्तः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद्ब्रह्मणि ते स्थिताः
इहे बातेर्जितः सर्गो ये साम्य स्थितं मनः निर्दोषं हि समं ब्रह्मा तस्माद् ब्रह्मणि ते स्थिताः न प्रहुष्यत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिर बुद्धिः असम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः न प्रहुष्यत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियं स्थिर बुद्धिः असम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते बाह्यस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते जेहि संस्पर्शजा भोगा दुःखयो नय एव ते आद्यन्तबन्तः कौन्तेय न ते सूरमते बुधः जेहि संस्पर्शजा भोगा दुःखयो नय एव ते आद्यन्तबन्तः कौन्तेय न ते सूरमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधदुभवं वेगं स युक्तः स सुखी नरः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधद्भवं वेगं स युक्तः स सुखी नरः युन्तः सुखन्तरा रामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति युन्तः सुखन्तरा रामः तथान्तर्ज्योतिरेव च स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वेधयतात्मानः सर्वभूतहिते रताः लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वेधयतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभीतो ब्रह्मनिर्वाणं वर्तते विदितात्मनम् कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभीतो ब्रह्मनिर्वाणं वर्तते विदितात्मनम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतीन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणाः विगतेच्छभयक्रोधो यः सदा मुक्त एव सः यतीन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणाः विगतेच्छभयक्रोधो
यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोग नाम पंचमोऽध्यायः। श्रोता बंधु जदि किछि त्रुटि थाए मार्जना करिबे। धन्यवाद। राधे राधे।